इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका लता। आदौ मुख्यवार्ताः। सम्पूर्णे देशे अद्य प्रभृति पञ्चदशतः अष्टादश आयुवर्गीयाणां किशोराणां सूच्यौषधम् आरब्धम्। आधारपत्रं विद्यालयीय अभिज्ञानपत्रं समेत्य राष्ट्रिय अभिज्ञापत्राणि पञ्जीकरणाय प्रदर्शितव्यानि भविष्यन्ति। देशे सप्तशताधिक सहस्र ओमिक्रोन प्रकरणानि समायातानि। साम्प्रतं यावत् अष्टषष्टि लक्षाधिक पञ्चचत्वारिंशदुत्तर शतं कोटि जनाः कोरोना सूच्यौषधं प्राप्तवन्तः। प्रधानमन्त्री नरेन्द्रमोदी श्वः इम्फाल नगरे द्वाविंशति विकास परियोजनानां आधारशिलां स्थापयिष्यति। शीर्षन्यायालये अद्यारभ्य वादश्रवणं दृश्यश्रव्यतन्त्रमाध्यमेन प्रारब्धम्। अपि च आकाशवाणी भारतस्य षट् प्रतिवेशिदेशानां भाषास् समाचार प्रसारणकालं प्रवर्धितवान्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अनवधानतां नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु। सामाजिकदूरतां पालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधमपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। देशे अद्य प्रभृति पञ्चदशतः अष्टादश आयुवर्गीयेभ्यः किशोरेभ्यः सूच्यौषध प्रदानं प्रारब्धम्। केन्द्रीय स्वास्थ्य मन्त्रालयः उक्तवान् यत् चतुरधिक द्विसहस्रतम वर्षात् प्राक् उत्पन्नाः किशोराः कोविशील्ड सहितं सकलम् अपि सूच्यौषधं स्वीकर्तुं शक्नुवन्ति। तत्रैव एतस्मात् आयुवर्गात् लघवः पञ्चदशतः सप्तदश वर्षीयाः किशोराः केवलं कोवैक्सीन प्राप्तुं समर्हाः सन्ति। ध्येयं यत् पञ्चदशतः अष्टादश आयुवर्गस्य प्रायः अष्टलक्षाधिक किशोराः सूच्यौषध प्राप्त्यर्थं कोविन वेबपटले पञ्जीकरणं कृतवन्तः सन्ति। पञ्जीकरणस्य प्रक्रिया जनवरी प्रथमदिनांकात् प्रारब्धा आसीत्। कोविड केन्द्रेषु अपि गत्वा पञ्जीकरण प्रक्रिया कारयितुं शक्यते। प्राशासनिक सूच्यौषध प्रदान केन्द्रेषु निःशुल्कं सूच्यौषधं प्रदीयते। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं केन्द्रं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च निःशुल्कं कोरोना सूच्यौषधं प्रापयति। वार्ताहरस्य अनुसारं विगते वर्षे जनवरी षोडशे दिनांके राष्ट्रिय कोविड सूच्यौषध प्रदानस्य अभियानं प्रारब्धम् आसीत्। तत आरभ्य साम्प्रतं यावत् देशस्य 90% योग्याः जनाः सूच्यौषधस्य प्रथमां मात्रां प्राप्तवन्तः। तत्रैव 65% जनेभ्यः महामार्याः उभयमपि सूच्यौषधं प्रदत्तम्। देशे साम्प्रतं यावत् सप्तशताधिक सहस्रं ओमिक्रोन रोगस्य प्रकरणानि पुष्टिंगतानि। एतेषु 39 600 रोगिणः स्वस्थाः अभवन्। ओमिक्रोन संक्रमणेन सर्वाधिकं ग्रस्तं महाराष्ट्रम् अस्ति। तत्र 10.5% ओमिक्रोन प्रकरणानि सन्ति। 51.3% ओमिक्रोन संक्रमणस्य प्रकरणानि दिल्ल्यां सन्ति। इदानीं यावत् ओमिक्रोन संक्रमणस्य प्रकरणानि 23 राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च सम्मुखम् आयातानि। अपि च राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् 68,545,000 कोटिलाभार्थिभ्यः सूच्यौषधं दत्तम्। स्वास्थ्यमन्त्रालयः अब्रवीत् यत् गते अहोरात्रे 30,000+ जनाः सूच्यौषधं प्राप्तवन्तः। भारतेन विगते नक्तन्दिवे 50,773,000 महामार्याः नवानि प्रकरणानि पुष्टिंगतानि। अत्र स्वस्थता प्रतिशतता समेध्य 98.20 परिमिता संजाता अस्ति। समाने एव काले प्रायः 10,000 जनाः एतस्मात् रोगात् विमुक्ताः अथ 23,000+ जनाः प्राणान् अत्यजन्। प्रधानमन्त्री नरेन्द्रमोदी श्वः मणिपुर त्रिपुरा राज्ययोः यात्रायां गमिष्यति।
सः इम्फाल नगरे अष्टशतोत्तर चतुःसहस्र कोटि रूप्यकाणां द्वाविंशति विकास परियोजनानां शिलान्यासं करिष्यति। मणिपुरे च श्रीमोदी सार्ध अष्टशतोत्तर एकसहस्र कोटि रूप्यकाणां व्ययेन निर्मितानां त्रयोदश विकास परियोजनानां उद्घाटनं करिष्यति। अथ सार्ध नवशतोत्तर द्विसहस्र कोटि रूप्यकाणां नव विकास परियोजनानां आधारशिलां संस्थापयिष्यति। एताः विकास परियोजनाः मार्गीय आधारभूत संरचना सम्बद्धाः, ग्राम्य विकास सम्बद्धाः, आवासीयाः, कला विकास सम्बद्धाः, संस्कृति सम्बद्धाश्च सन्ति। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अस्य मासस्य पञ्चम्यां तिथौ पंजाब प्रान्तस्य फिरोजपुरं गमिष्यति। तत्र सः अनेकासां विकास परियोजनानां आधारशिलं स्थापयिष्यति। एतस्मिन् परियोजना निर्माण कार्ये भूयोऽपि सार्ध सप्तशताधिक चत्पंचाशत् मुद्रायाः व्ययः भविष्यति। परियोजनास् दिल्ली अमृतसर कटरा राजमार्गस्य निर्माणं, रेलपट्टिका विस्तारः, फिरोजपुरे पीजीआई उपग्रह केन्द्रस्य स्थापना सम्मिलिताः सन्ति। अत्रान्तरे कपूरथला होशियारपुरयोः चिकित्सा महाविद्यालय द्वयस्य निर्माणाय आधारशिलां चापि श्रीमोदी स्थापयिष्यति। शीर्षन्यायालयः निर्णयं कृतवान् यत् अद्य आरभ्य अग्रिमं द्विसप्ताहं यावत् दृश्यश्रव्यतन्त्रमाध्यमेन वादश्रवणं विधास्यते। निर्णयोऽयम् ओमिक्रोन संक्रमणस्य प्रकोपं ध्यात्वा गृहीतः अस्ति। एतद्विषयिणी सूचना शीर्षन्यायालयस्य प्रबन्धाधिकारिभिः गतसायं प्रकाशिता। अवधेयं यत् शीर्षन्यायालयेन गतवर्षस्य अक्टूबर मासे न्यायालयीय कार्यप्रणालेः साक्षात् प्रक्रिया प्रारब्धा आसीत्। इतः प्राक् महामारीं निध्याय गतवर्षस्य मार्च मासात् आरभ्य सितम्बर मासं यावत् शीर्षन्यायालये वादश्रवणं दृश्यश्रव्य प्रणालिकया एव विधीयमानम् आसीत्। इलाहाबादोच्च न्यायालयं समेत्य अन्ये चापि प्रदेशस्थाः उच्चन्यायालयाः दृश्यश्रव्यतन्त्रद्वारा एव वादश्रवणं करिष्यन्ति इति निर्णयं विहितवन्तः सन्ति। आकाशवाण्याः वैदेशिक भाषा प्रभागः प्रतिवेशि भाषाणां प्रसारण कालांशं वर्धितवान् अस्ति। एतदन् साम्प्रतं सार्धैक होरातः वरिवर्ध्य त्रिहोरात्मकः समयः कृतः अस्ति। एताः भाषाश्च सन्ति दरी, पश्तो, बलूची, चाइनीज, नेपाली, तिब्बतीयन इत्येताः। एते कार्यक्रमाः यूट्यूब न्यूज ऑन एआईआर एप इति तन्त्रांशे, डीडी फ्री इति प्रसारणे, शॉर्ट वेब रेडियो फ्रीक्वेंसी मध्ये च प्रसारयिष्यन्ते। अद्यारभ्य जम्मू कश्मीर इति केन्द्रशासिते प्रदेशे पञ्चदशतः सप्तदश वर्षीयाणां छात्राणां सूच्यौषध प्रयोगाभियानं समारब्धम्। एतन्निमित्तम् अधिराज्यं विंशत्युत्तरैकसहस्रमितानि सूच्यौषधीकरण केन्द्राणि स्थापितानि सन्ति। शिक्षाविभागेन सह व्यवस्थां सुमेल्य प्रशासनं एतानि केन्द्राणि जनपद संभाग खण्डस्तरेषु च स्थापितानि सन्ति। कार्यक्रमस्य अस्य शुभारम्भः जम्मूखण्डे राज्यपालेन मनोज सिन्हा इत्यमुना गांधीनगरस्य राजकीय माध्यमिक बाल विद्यालये कृतः, अपि च मुख्य स्वास्थ्य सचिवेन विवेक भारद्वाजेन कश्मीर क्षेत्रे राजकीय कन्या उच्चतर माध्यमिक विद्यालय कोठीबाग श्रीनगरे आरब्धः। छात्राः सूच्यौषधीकरणानन्तरं अर्धहोरां यावत् केन्द्रे एव निरीक्ष्यन्ते, तदनन्तरम् एव ते ततः गन्तुं प्रभवन्ति। अद्य मध्याहे श्रीनगरे आरक्षिबलै एक लश्कर ए तैयबा इत्यस्य आततायी व्यापादितः। कश्मीर प्रभागस्य आरक्षिप्रमुख विजय कुमार उक्तवान् यत् निहतोऽयम् आततायी नैकास् आततायी घटनास् संलिप्त अन्विष्यमाण च आसीत्।
भारतीय निर्वाचनायोग पंच निर्वाचन सम्बद्धानां राज्यानां मुख्य सचिवान् प्रति पत्रं लिखित्वा कोविड रोधि सूच्यौषधीकरणाभियाने तीव्रताम् आनेत्ं निर्दिष्टवान्। विगत सप्ताहे मुख्य निर्वाचनायोग सुशील चन्द्रा उत्तरप्रदेशस्य लखनऊ नगरे वार्ताहरान् सम्बोधयन् अकथयत् यत् सामाजिक दूरताम् अभिलक्ष्य आगामि उत्तरप्रदेशीय निर्वाचने प्रात अष्टवादनत षड्वादनं यावत् करिष्यते इति वार्ता।